गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिः सेदसादनम्। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामभित्यवतो। श्रीगुरुभ्यो नमः। अथ मंत्रपुष्पम् ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चंद्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। यो अग्निरायतनं वेद आयतनवान् भवति। आपो वा अग्निरायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति।
भवति आयतनवान् भवति वायुर्वा अपामायतनम् वायुर्वा अपामायतनम् वायुर्वा अपामायतनम् वायुर्वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यो वायोरायतनं वेद यो वायोरायतनं वेद यो वायोरायतनं वेद यो वायोरायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै वायोरायतनम् आपो वै वायोरायतनम् आपो वै वायोरायतनम् आपो वै वायोरायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति असौ वै तपन्नपामायतनम् असौ वै तपन्नपामायतनम् असौ वै तपन्नपामायतनम् असौ वै तपन्नपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यो मुष्यतपत आयतनं वेद यो मुष्यतपत आयतनं वेद यो मुष्यतपत आयतनं वेद यो मुष्यतपत आयतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आपो वा अमुष्यतपत आयतनम् आपो वा अमुष्यतपत आयतनम् आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति